प्रिय भक्तों, हिंदू धार्मिक ग्रंथों में धन प्राप्ति के कई उपाय बताए गए हैं। इन उपायों को सही तरीके से करने पर अचानक धन प्राप्ति का योग बनता है। लोग धन प्राप्ति के लिए कई तरह के उपाय करते हैं। आज हम आपको कुछ ऐसे उपाय बताएंगे जिनका वर्णन धार्मिक ग्रंथों में किया गया है। वेदों और पुराणों के जानकारी के अनुसार यदि आप इन ग्रंथों में बताए गए उपाय करते हैं तो आप भी धन प्राप्त कर सकते हैं। खास तौर पर माता लक्ष्मी की विशेष पूजा अर्चना करने से अपार धन संपत्ति की प्राप्ति होती है। प्रिय भक्तों, आज हम आपको ऐसा मंत्र बताने जा रहे हैं जिसका कि आप 108 बार जाप करते हैं या सुनते हैं तो आपको अवश्य ही फायदा होगा। और ये मंत्र यह रहा, याद रखें, इस मंत्र को कम से कम 108 बार जपें या सुनें। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णु प्रिये कुबेर स्वामिनी आत्मा लक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी। सुखदायिनी लक्ष्मीरूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी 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 सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेर स्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मी रूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मीरूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी लक्ष्मीरूपेण विष्णुप्रिये कुबेरस्वामिनी आत्मलक्ष्मी नमोस्तुते। धनदायिनी वरदायिनी सुखदायिनी।